ॐ हनुमान् श्रीपदो वायुपुत्रो रुद्रो नघोजरः अमर्त्युर्वीरवीरश्च ग्रामावासो जनाश्रयः धनधो निर्गुणः शूरो वीरो निधिपतिर्मुनिः पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशकः शिवः शर्वपरो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भर्गवान् देवो विश्वहेतुर्जनाश्रयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वध्येयकलाधरः प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः बालो वृद्धो युवा तत्त्वम् तत्त्वगम्यः सुखोऽह्यजः अञ्जनासूनुरव्यग्रो ग्रामशान्तो धराधरः भूर्भुवस्वर्मर्हलोको जनो लोकस्तपोव्ययः सत्य ओङ्कारगम्यश्च प्रणवो व्यापकोमलः शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः गोष्पदीकृतवाराशिः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षप्राणापहारकः पूर्णसत्त्वपीतवासाः दिवाकरसमप्रभः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः भूभुक्तारः हतारातिः गर्वपर्वतभेदनः हेतुर्मा प्रांशुबीजम् च विश्वभर्ता जगद्गुरुः जगत्त्राता जगन्नाथो जगदीशो जनेश्वरः जगत्पिता हरिश्रीशो गरुडस्मयभञ्जनः पार्थध्वजो वायुपुत्रो अमितपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मो पुच्छो रामेष्ट एव च सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्नतिः सद्गतिर्भुक्तिर्मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्च जेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतो वसुस्त्रीभुवनेश्वरः श्रीरामदूतः कृष्णश्च लङ्काप्रासादभञ्जनः कृष्णकृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता च मूर्तिग्रह ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः समीरतनुजो वीरो वीरमारोजयप्रदः जगन्मङ्गलदः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिः जगत्पावनपावनः देवेशोजितरोदश्च रामभक्तिविदायकः ध्याता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः ज्ञानदः प्राणो जगत्प्राणसमीरणः विभीषणः प्रियः शूरो पिप्पलाश्रयसिद्धिदः सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपीशः पुण्य राशिर्द्वादश राशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणः प्राणदाता च सीता जीवनहेतुकः रामधेयो ऋषिकेशो विष्णुभक्तो जटीबली
देवारिदर्पः होता कर्ता हर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यः तपः साध्यो मरीश्वरः जानकी घनशोकोत्थ तापहर्ता परात्परः वाङ्मयः सदसद्रूपः कारणम् प्रकृते परः भाग्यदो निर्मलो नेता उच्चलङ्काविदाहकः उच्चबद्धो यातु धानरिपुप्रियः छायापहारी भूतेषु लोकेश सद्गतिप्रदः लवङ्गमेश्वर क्रोधः क्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः भक्तानुकम्पी विशेषः पुरुहूतः पुरन्दरः अग्निर्विभावसुर्भास्वान् यमो निर्वृतिरेव च वरुणो वायुगतिमान् वायुः कौबेर ईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यो शनैश्चरः राहुकेतुर्मरुद्धोता धाता हर्ता समीरजः मशकीकृतदेवारिः दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्बोज सेतुबन्धविशारदः स्वाहा स्वधा हविकव्यम् हव्यकव्यप्रकाशकः स्वप्रकाशो महावीरो लघुश्चामितविक्रमः प्रडीनोडीनगतिमान् सद्गतिस्पुरुषोत्तमः जगदात्मा जगद्योनिः जगदन्तोऽख्यनन्तकः विपाप्मा निष्कळङ्कश्च महान् महदहङ्कृतिः खं वायुः पृथिवी ह्यप् वह्निर्दिक्पालयेव च क्षेत्रज्ञक्षेत्रपालश्च पल्वलीकृतसागरः हिरण्मयः पुराणश्च खेचरो भूचरो मनुः हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योद्गीतश्च वेदवेदाङ्गपारगः प्रतिग्रामस्थितः साध्य स्फूर्तिदाता गुणाकरः नक्षत्रमालिभूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिरनुत्तमः पुण्यश्लोकपुरारातिर्ज्योतिष्मान् शार्वरीपतिः किलिकिल्यारवत्रस्त भूतप्रेतपिशाचकः ऋणत्रयः हरः सूक्ष्म स्थूलः सर्वगतः पुमान् अपस्मारहरः स्मर्ते श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारप्रजद्वारो मोक्षद्वारम् कपीश्वरः नादरूपः परब्रह्मा ब्रह्मा पुरातनः एको नैको जनः शुक्लः स्वयम् ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहस्वनः बृहत्कर्णो बृहन्यासो बृहन्नेत्रो बृहद्गणः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्चक्तिर्बृहद्वाञ्चा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादि कलाधरः सप्तपाताळगामी च मलयाचल संश्रयः उत्तराशास्थितः श्रीदो दिव्यौषधवशः खगः शाखामृगः कपीन्द्रश्च पुराणश्रुतिसञ्चरः चतुरो ब्राह्मणो योगी योगगम्यपरात्परः अनाधिनिधनो व्यासो वैकुण्ठपृथिवीपतिः पराजितो जिताराशिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिकालपरात्परः
मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वम् तत्त्वप्रकाशकः शुद्धो बुद्धो नित्ययुक्तो युक्ताकारो जयप्रदः प्रलयोमितमायश्च मायातीतो विमत्सरः मायानिर्जितरक्षश्च मायानिर्मितविश्वपः मायाश्रयश्च निर्लेपो मायानिर्वञ्चकः सुखः सुखी सुखप्रदो नागो महेशकृतसंस्थवः महेश्वरः सत्यसन्धः शरभः कलिपावनः रसोरसज्ञः सम्मानः तपश्चक्षुश्च भैरवः घ्राणो गन्धस्पर्शनम् च स्पर्शोऽहङ्कारमानदः नेति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः भृगुर्वसिष्ठश्च वनः तुम्बुर्नारदो मलः विश्वक्षेत्रम् विश्वबीजम् विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्त्र मन्त्रो मन्त्रयुतस्वरः राजेन्द्रो भूपतिः कण्ठ माली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामदुगुत्तमः गणपः केशपो भ्राता पिता माता च मारुतिः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् कामजित्कामदहन कामः काम्यफलप्रदः मुद्रापहारिरक्षोघ्नः क्षितिभारहरो बलः नखदंश्रायुधो विष्णु भक्तो भयप्रदः दर्पः दर्पदो दृप्त शतमूर्तिरमूर्तिमान् महानिधिर्महाभोगो महाभोगो महार्थदः महाकारो महायोगी महातेजा महाद्युतिः महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्भोदिलङ्घनः सिंहो नित्यो धर्मप्रमोदनः जितामित्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरि दक्षिणः सिद्धार्थः सिद्धिदः सिद्धिः सङ्कल्पः सिद्धिहेतुकः सप्तपातालभरणः सप्तर्षिगणवन्दितः सप्ताब्दिलङ्घनो वीरः सप्तदीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तलोकैकमकुटः सप्तभूतास्वराश्रयः सप्तचन्धोनिधिः सप्त छन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंशयः मेधावी कीर्तिदः शोक हरिदौर्भाग्यनाशनः सर्ववश्यकरो भर्गो दोषघ्नः पुत्रपौत्रदः प्रतिवादी मुखस्तम्भो दुष्टचित्तप्रसादनः पराभिचारशमनो दुःखघ्नो बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नरनाथो महेश्वरः मेखलीकवची खड्गी राजिष्णुर्विष्णुसारथिः बहुयोजनविस्तीर्ण पुच्छपुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचग्रहघातुकः बालग्रहविनाशी च धर्मो नेता कृपाकरः उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः शतमन्युस्तुतस्तुत्य महातेजो महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोघ्नहस्तो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवनहेतुश्च मेघश्यामोपरात्मकः समीरतनयो बोधा तत्त्वविद्याविशारदः
अमोघो मोघवृद्धिश्च इष्टदो निष्टनाशकः अर्थोऽनर्थापहारी च समर्थो रामसेवकः अर्थी धन्यः सुरारातिः पुण्डरीकाक्ष आत्मभूः सङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतुकृद्रामसारथिः आनन्दः परमानन्दो वत्स्यः कूर्मो निधिशमः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुराध्यक्षो विश्रमो जगताम् पतिः जगन्नाथः कपिश्रेष्ठः सर्वावासः सदाश्रयः सुग्रीवादिस्तुतः शान्तः सर्वकर्माप्लवङ्गमः नखदारितरक्षश्च नखायुधविशारदः कुशलः सुधनः शेषो वासुकिस्तः सर्वः स्वर्णवर्णो बलाढ्यश्च रामपूज्यो घनाशनः कैवल्यदीपः कैवल्यो गरुडपन्नगो गुरुः किल्यारावहताराति गर्वः पर्वतभेदनः वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ततापनिवारकः शरणम् जीवनम् भोक्ता नानाचेष्टो ह्यचञ्चलः सुस्वस्थोष्ठास्य हा दुःख शमनोपवनात्मजः पावनः पवनकान्तो भक्तगः सहनो बलः मेघनादरिपुर्मेघ नादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः सताङ्गतिः श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकः अस्थूलस्त्वर्णनुर्वर्गो देवः संहृतिनाशनः अध्यात्मविद्यासारश्च अध्यात्मकुशलः सुधिः अकल्मषः सत्यहेतुः सत्यगः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यसत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः सुधिः भद्ररूपो रुद्ररूपः सरूपश्चित्ररूपधृत् मैनाकवन्दितः सूक्ष्म दर्शनो विजयोजयः क्रान्तदिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठप्रसन्नात्मा हृस्वनासो वृकोदरः लम्बोष्टः कुण्डलीचित्र माली योगमिदाम्बरः विपश्चित्कविरानन्द विग्रहोऽनन्यशासनः फल्गुनी सूनुरव्यग्रो योगात्मा योगतत्परः योगवेद्यो योगकर्ता योगयोर्निदिगम्बरः अकारादिक्षकारान्त वर्गनिर्मितविग्रहः उलूखमुखसिंहः संस्तुतः परमेश्वरः शिष्टजङ्गः शिष्टजानुः शिष्टपाणिः शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुः गसिष्णुस्ताणुरेव च हरिरुद्रानुकृद्वृक्ष कम्पनो भूमिकम्पनः गुणप्रवाहसूत्रात्मा वीतरागस्तुतिप्रियः नागकन्याभयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो नपायो वेदपारगः अक्षरपुरुषो लोकनाथो रक्षप्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्धपुरुष्वतः श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः पञ्चाक्षरः परः पञ्च मातृको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रियरिपुः धृतदण्डो दशात्मकः अप्रपञ्चः सदाचार शरसेन विदारकः वृद्धप्रमोदश्चानन्दः सप्तजिह्वापतिर्धरः
नवद्वारपुराधारः प्रत्यग्रः सामगायकः षट्चक्रधामा स्वर्लोको भयगृह्मानदो मदः सर्ववश्यकरः शक्तिः नेता चानन्तमङ्गलः अष्टमूर्तिधरो नेता विरूपस्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः लोहाङ्गः सर्वविद्वन्वि षट्कलः सर्व ईश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञः तारको ब्रह्म तत्परः त्रिमार्गवसतिर्भीमः सर्वदुःखनिबर्हणः ऊर्ध्वस्वान्निर्गणः शूली माली गर्भो निशाचरः रक्ताम्बरधरो रक्तो रक्तमाला विभूषणः वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कविः शाकिनी ढाकिनी यक्ष रक्षो भूतौघभञ्जनः सद्यो जातः कामगतिः ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तप्लवङ्गमः चतुर्नवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् अङ्गदप्रियईडितः स्मृतिबीजम् सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारश्री भूदुर्गा च कामधृक् सदा गतिर्मातरिष्वा रामपादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृत् रामदूतो लोकबन्धुः अन्तरात्ममनोरमः श्रीरामध्यानकृद्वीरः सदा किम् पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिरनामयः पुण्यश्लोकः परानन्दः परेशप्रियसारथिः लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावारगतिर्गुरुः समस्तलोकसाक्षी च समस्तसुरवन्दितः सीतासमेत श्रीराम पादसेवाधुरन्धरः श्रीआञ्जनेय सहस्रनामस्तोत्रम् सम्पूर्णम्।